दशमस्कन्धः अथ द्विपञ्चाशत्तमोऽध्यायः 52nd chapter श्रीशुक उवाच इत्थं सोऽनुगृहीतोऽङ्ग कृष्णेन इक्ष्वाकुनन्दनः तं परिक्रम्य सन्नम्य निश्चक्राम गुहामुखात् सवीक्ष्य शुल्लकान् मर्त्यान् पशूभिरुद्वनस्पतीन् मत्वा कलियुगं प्राप्तं जगाम दिशमुत्तराम् तपश्रद्धायुतो धीरः निस्सङ्गो मुक्तसंशयः समादाय मनः कृष्णे प्राविशद्गन्धमादनं बदर्याश्रममासाद्य नरनारायणालयम् सर्वद्वन्द्वसः शान्तः तपसा आराधयद्धरिम् भगवान् पुनराव्रज्य पुरी यवनवेष्टिता हत्वा म्लेच्छबलं निन्ये तदीयं द्वारकां धनं नीयमाने धने गोर्भिः नृभिश्च अच्युतचोदितैः आजगामजरासन्दः त्रयोविंशत्यनीकपः विलोक्य वेगरभसं रिपुसैन्यस्य माधवो मनुष्यचेष्टामापन्नौ राजन् दुद्रुवतुल्धृतम् विहाय वित्तं प्रचुरम् अभीतो भीरुभीतवत् पद्याबद्धबलाशाभ्याम् चेरतुः बहुयोजनम् पलायमानौ तौ दृष्ट्वा मागधः प्रहसन् बले अन्वदावत्कृतानीकैः ईशयोः अप्रमाणवित् प्रद्युत्य दूरं संस्रान्तौ तुङ्गमारुहदां गिरिं प्रवर्षदाख्यं भगवान् नित्यदा यत्र वर्षते गिरौ नीनो वाज्ञाय न अधिगम्य पदं नृप ददाह गिरिमेधोभिः समन्तादग्निमुत्सृजन् तद उत्पत्त्यदरसा दह्यमानजगादुभौ दशैकयोजनो तुङ्गानिपेततुर् अधो भुवे अलक्ष्यमानो रिपुना सानुगेन यदुत्तमो स्वपुरं पुनरः पुनः आयातौ समुद्रपरिखां नृप सोऽपि दग्धो इति वृषा मन्वानो बलकेशवो बलमाकृष्य सुमहत् मगधान् मागधो ययौ अनर्ताधिपति श्रीमान् रैवतो रेवतीं सुताम् ब्रह्मणा चोदितः प्रादात् बलायेति पुरोदितम् भगवानपि गोविन्द उपयुने कुरुद्वः वैरपकसुधां प्रियो माद्रां स्वयंवरे प्रमत्यदरसा राज्ञः शाल्वादीन् शैद्यपक्षगान् पश्यतां सर्वलोकानां तार्क्ष्यपुत्रस्तुधामेव राजोवाच भगवान् भीष्मकसुधां रुक्मिणीं रुचिराणां राक्षसेन विधानेन उपयेम इति श्रुतम् भगवान् श्रोतुमिच्छामि कृष्णस्य अमिततेजसः यथा मागधशाल्वादीं जित्वा कन्यामुपाहरत् ब्रह्मन् कृष्णकथाः पुण्या माध्वीर्लोकमनापगाः को नु तृप्येत शृण्वानः श्रुतक्यः नित्यनूतनाः श्रीशुक उवाच राजासीत् भीष्मको नाम विदर्भाधिपतिर्महान् तस्य पञ्चाभवन् पुत्राः कन्यका च वरानना रुक्मज्ञजो रुक्मबाहुरनन्दनः रुक्मकेशो रुक्ममाली रुक्मिण्येषां स्वसा सती सौपश्रुत्य मुकुन्दस्य रूपवीर्यगुणश्रियः गृहागतैः गीयमानाः तं मेने सदृशं पतिं तामुग्धिलक्षणम् उदार्य रूपशीलगुणाश्रया कृष्णस्य सदृशीं भार्यां समुद्बोढुं मनोदधे बन्धूनामिच्छता दातुं कृष्णाय भगिनीं नृप ततो निवार्य कृष्णद्विड रुक्मीशैद्यम् अमन्यत् तदा वैदर्भ्यं विचिन्त्याप्तं द्विजं कच्चित् कृष्णाय प्राहिणो द्रुतं द्वारकां समभ्येत्य प्रतिहारे प्रवेशितः अपश्यदाद्यं पुरुषम् आसीनं काञ्चनासने दृष्ट्वा ब्रह्मण्यदेवः
तम् अवरुह्य उपवेश्य अर्हया चक्रे यथात्मानं दिवौकसः तं मुक्तवन्तं विश्रान्तम् उपगम्य सतां गतिः पाणिनाभिमृशन् पादौ अव्यग्रस्तम् अपृच्छत् कच्छद्विजवर्गश्रेष्ठ धर्मस्य सम्मतः वर्तते न अधिकृच्छ्रेण सन्तुष्टं मनसः सदा सन्तुष्टो यर्हि वर्तित ब्राह्मणो येन केनचित् अहीयमानस्वाधर्मात् न हि यस्या अखिलकामधुक् असन्तुष्टः लोकान् आप्नोत्यपि सुरीश्वरः अकिञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः विप्रान् स्वलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् निरहङ्कारिणः शान्तान् नमस्ये शिरसौ असकृत् कच्चित् कुशलं ब्रह्मन् सुखं वसन्ति विषये पाल्यमाना समे प्रियः यदस्त्वमागतो दुर्गं निस्तीर्येकयदिच्छया सर्वं नो ब्रूह्य कुक्यं चेत् किं कार्यं करवामते एवं संपृष्टः ब्राह्मणः पीला गृहीतदेहे तस्मै सर्वम् अवर्णयत् रुक्मिण्युवाच श्रुत्वा गुणान् भुवनसुन्दर शृण्वतां ते निर्विश्य कर्णविवरैः हरतोऽङ्गतापम् रूपं दृशादृशिमताम् अखिलार्चना त्वय्यच्युता विशति चित्तमपत्रपम् मे का त्वा मुकुन्द महती कुलशील रूप विद्यावयोद्रविनधामभिः आत्मतुल्यम् धीरापतिं कुलवती न वृणीत काले नृसिंह नरलोकमनोभिरामम् तन्मे भवान् खलु वृतः पतिरङ्गजायागा आत्मार्पितश्च भवतोऽत्र विभो विधेहि महावीरभागम् अभिमर्शतु चैद्यात् को वायुवन् मृगपतेः बलिम् अम्बुजाक्षा पूर्तेष्टदत्तनियमव्रतदेव विप्रगुर्वर्चनादिविरलम् भगवान् परेशः आराधितो यदि गदाग्रजयेत्यपा गृह्णातु मेन दमघोष सुतादयोन्ये शोभाविनी त्वमजितो अद्वहने विदर्भान् गुप्तः समेत्य पृतनापतिभिः परीतः निर्मत्य चैद्यमगतीन्द्रबल मान् राक्षसेन विधिनोद्वह वीर्यशुल्का अन्तःपुरान्तरचरीमनिहत्य बन्धून् त्वामुद्वहे कथमिति प्रवदाम्युपायम् पूर्वेद्युरस्ति महती कुलदेव्या यस्यां बहिर्नववधूः गिरिजामुपेयात् यस्याङ्घ्रिपङ्कजरजस्तपनं महान्तो वाचन्त्युमापतिरिवात्मतमोपहत्यै ह्यर्ह्यम्बुजाक्ष न लभेय भवत्प्रसादम् जह्यामसून् व्रतकृता शतजन्मभिः स्यात् ब्राह्मण उवाच इत्येत्ये गुह्यसन्देशा यदुदेव मया हृताः निर्मिष्य कर्तुं यच्छान्न क्रियतां तदनन्तरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणी उद्वाह प्रस्तावे विपञ्चाशत्तमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द